नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। भाव प्रत्ययार्थ निर्णय। भाव प्रत्ययार्थमाह कृत्तद्धित समासेभ्यो मतभेद निबंधनम त्वतलोरर्थकथनम टीकायां हरिणा कृतम। कृत्तद्धित समासेभ्यः संबंधाभिधानं भाव प्रत्ययेन अन्यत्र रूढ्यभिन्न रूप अव्यभिचरित संबंधेभ्यः इति वार्तिकवचनम् इति मीमांसकादीनां भ्रमम् अपाकुर्वन् अत्र आह टीकायामिति। भर्तृहरिणा महाभाष्य टीकायामित्यर्थः। त्वतलोरिति भावप्रत्ययमात्र उपलक्षणम्। अयमर्थः समासादो शक्तिः कल्प्यमाना राजादिसम्बन्धविशिष्टे कल्प्यते इत्युक्तम्। तथा च तदुत्तरभावप्रत्ययः सम्बन्धं वदतीत्यर्थः। एतावत्पर्यन्तम्। अत्र भावप्रत्ययार्थः कः? अत्र के विषयाः ज्ञातव्याः? भावप्रत्ययः नाम तस्य भावस्त्वतलौ। तस्य भावस्त्वतलौ सूत्रेण त्वप्रत्ययः त्वल्प्रत्ययश्च विहितः। त्वतलौ विहितौ तेन सूत्रेण। तत्र तस्मिन्नर्थे विहितः प्रत्ययः भावे भवति कृत्वा तस्य अर्थः कः? इदानीं लोके त्वप्रत्ययेन साकं मनुष्यत्वं, नीलोत्पलत्वं, कृष्णसर्पत्वं सर्वत्र त्वा योज्यते खलु। अयं भावप्रत्ययः इत्युच्यते। तर्हि भावप्रत्ययान्तस्य कः अर्थः इति विचारः। तदर्थम् अयं ग्रन्थः आरब्धः। किं वचनमस्ति? कृत्तद्धितसम्बन्धेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन अन्यत्र रूढ्यभिन्नरूप अव्यभजरितसम्बन्धेभ्यः इति वचनं, सम्पूर्णं वचनं। परन्तु अस्माभिः किमुच्यते? कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन इत्येतावत्पर्यन्तमेव लोके व्यवहारः अस्ति। द्वितीयवाक्यस्य तथा लोके व्यवहारः नास्ति। व्यवहारं न उच्चारणं कुर्वन्ति। अतः कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन भवति। भावप्रत्यये नाम त्वप्रत्ययेन, त्वल्प्रत्ययेन। शै भावे ये प्रत्ययाः विहिताः तैः प्रत्ययैः। पश्यन्तु, कृत् तद्धित समास। अत्र कृत् नाम प्रत्ययः। प्रत्ययग्रहणे तदन्तग्रहणं कृदन्तात्। तद्धितः प्रत्ययः तद्धितान्तात् नाम समासान्तात्। नाम समासान्तात् न, कृत्तद्धितपदं तदन्तपरं भवति। कृदन्तात् तद्धितान्तात् समासाच्च परः यः भावप्रत्ययः। अवगतं वा? कृत् प्रत्ययः तद्धितः प्रत्ययः इति कृत्वा कृदन्तात् तद्धितान्तात्। एवं कृदन्तात् परः यः भावप्रत्ययः, तद्धितान्तात् परः यः भावप्रत्ययः, समासाच्च परः यः भावप्रत्ययः किं वदति? सम्बन्धं वदति। अर्थं वा?
एवं सूक्ष्मार्थः कः कृदन्तात् परः यः भावप्रत्ययः तद्धितान्तात् परः यः भावप्रत्ययः समासाच्च परः यः भावप्रत्ययः सम्बन्धं वदति। अतः सम्बन्धार्थे अयं प्रत्ययः भवति इति सामान्यतः अस्ति। पश्यन्तु, कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन येषु स्थलेषु अन्यत्र रूढि अभिन्न रूप अव्यभिचरित संबंधेभ्यः रूढि अभिन्न रूप अव्यभिचरित संबंधेभ्यः इति वचनम्। अत्र कृत्तद्धितपदं तदन्तपरं कृतः कृत् प्रत्ययः भवति, तद्धितः प्रत्ययः भवति, प्रत्ययग्रहणे तदन्तग्रहणमिति कृत्वा तत्र का विभक्तिरस्ति? कृत्तद्धितसमासेभ्यः, अतः भ्यस्प्रत्ययः पंचमी प्रत्ययः, अतः विहितेन इत्यध्याहार्यम्। एवं कृदन्तात् विहितेन तद्धितान्तात् विहितेन समासात् विहितेन भावप्रत्ययेन अयमर्थः बोध्यते इति। तत्र विधिरप्यस्ति निषेधोऽप्यस्ति। कृत्तद्धितसम्बन्धेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन विधिः, अन्यत्र रूढ्यभिन्न रूप अव्यभिचरित संबंधेभ्यः इति। एवं कः अर्थः वक्तव्यः इति चेत् रूढि अभिन्न अव्यभिचरित शब्दान् वर्जयित्वा त्यक्त्वा कृत्तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन भवति। इदानीं स्थानिवत् सूत्रमस्ति, स्थानिवदादेशो अनल्विधौ। तत्र विधिरप्यस्ति निषेधोऽप्यस्ति। स्थानिवदादेशः विधिवाक्यम्, अल्विधौ इति निषेधवाक्यम्, अतः अनल्विधौ स्थानिवद्भावः न भवति इत्यस्ति खलु। तद्वदेव रूढिशब्दाः, अभिन्नशब्दाः, अव्यभिचरितशब्दाः, तान् सर्वान् त्यक्त्वा कृत्तद्धितसमासेभ्यः परः यः भावप्रत्ययः सः सम्बन्धम् अभिवदति। एवम् अवगतं खलु? नेक्स्ट कृदन्तात् तद्धितान्तात् समासाच्च परः यः भावार्थकप्रत्ययः सः किम् अभिददाति? सम्बन्धम् अभिददाति। रूढेः अभिन्नरूपात् अव्यभिचरितसम्बन्धेभ्यश्च अन्यत्र सम्बन्ध एव भावप्रत्ययार्थः इति। नाम तद्भिन्नस्थले एव सम्बन्धः भावप्रत्ययार्थः भवति। कृदन्तेभ्यः विहितेन तद्धितान्तेभ्यः विहितेन समासाद् विहितेन भावप्रत्ययेन सम्बन्धाभिधानं प्रकारतया संसर्गतया वा भासते इति सामान्यतः अर्थः। तर्हि एकैकस्यापि उदाहरणं किम्? सूत्रे किमस्ति? भावप्रत्ययेन इत्यस्ति। तर्हि भावप्रत्ययः कः अस्ति? एक एव, त्वप्रत्ययः। तर्हि इतरेपि सन्ति, इतरेपि प्रत्ययाः सन्ति भावप्रत्ययाः। तर्हि तेषां ग्रहणं भवति वा न वा? कृतं वा? इत्युक्ते तद् उपलक्षणम्, उपलक्षणमिति वदन्ति। उपलक्षणविधया अन्येषामपि ग्रहणम्। उपलक्षणं नाम वक्तव्यस्य एकदेशकथनं। वक्तव्यस्य एकदेश इदानीं पश्यन्तु, मध्याह्ने भवान् आगच्छति खलु पाठार्थम् इति वदामः। अहं किम् उक्तवान्? भवान् आगच्छति खलु इत्युक्ते अन्येपि आगमिष्यन्ति। वक्तव्यस्य एकदेशकथनं नाम भवन्तः आगमिष्यन्ति खलु इत्यर्थे भवान् आगमिष्यति खलु इति। वक्तव्यस्य एकदेशकथनम् उपलक्षणम्। अतः भावशब्दः अत्र त्वप्रत्ययः अस्ति खलु, अन्येषां प्रत्ययानामपि उपलक्षणं भवति। अतः अन्येषामपि प्रत्ययानां सम्बन्ध एव अर्थः भवति। रूढि अभिन्न रूप अव्यभिचरित संबन्धान् विना, शब्दान् विना। तर्हि कृदन्तस्य उदाहरणं किम्? पाचकः। पच धातोः नुल् प्रत्यये
नुल् प्रत्यये किमवशिष्यते लकारस्य केन सूत्रेण निस्संज्ञा हलन्त्यसूत्रेण निस्संज्ञा नकारस्य टुटु सूत्रेण निस्संज्ञा उभयोः सूत्रेण लोपे पच् उ इत्यस्य कः आदेशः योरनागसूत्रे नकादेशे पच् अक अनन्तरं ऊर्ध्वौ पाचक पाचक इति जाते पाचक इति विशिष्टाः शुभाधिकार्येषु कृतेषु पाचकः पाचकः इत्यस्य कः अर्थः पाककर्ता कृतः कृत्प्रत्ययः कर्तृर्थे विहितः इति कृत्वा पाचकः नाम पाककर्ता इत्यस्ति तत्र पाचकः इति कृदन्तमस्ति खलु तस्मात् भावप्रत्ययः कृतः पाचकत्वम् एव न वा पाचकत्वम् इत्यस्ति पाचकः इत्यस्य पाकसम्बन्धी आश्रयः अपक्तृत्वम् तत्र कः प्रत्यये कृते किं भवति क्रियाकारकभावसम्बन्धः त्वप्रत्ययार्थः सम्बन्धः खलु अर्थः अतः क्रियाकारकभावसम्बन्धः त्वार्थः नाम त्वप्रत्ययस्य अर्थः पाचकः इति कृदन्तं भवति कृदन्तात् भावप्रत्यये त्वप्रत्यये कृते पाचकत्वम् अतः क्रियाकारकभावसम्बन्धः अत्र किं भवति त्वार्थः त्वप्रत्ययस्य अर्थः भवति तद्धितान्तस्य उदाहरणं किम् औपगवः उपगोः अपत्यम् तस्यापत्यं सूत्रेण अण्प्रत्यये औपगवः तस्मात् अण्प्रत्ययः अवगतं वा तस्मात् अण्प्रत्यये औपगवः तस्मात् त्वप्रत्ययः औपगवत्वम् तत्र कः सम्बन्धः अपत्यापत्यवत् सम्बन्धः नाम जन्यजनकभावसम्बन्धः इत्यर्थः तत्रैव महान् विचारः अस्ति तद्धितान्तस्य उदाहरणं यद् वर्तते औपगवः इत्यत्र विचारणीयः तत् पश्यामः एवञ्च कः अर्थः अपत्यापत्यवत् सम्बन्धः भावप्रत्ययार्थः तृतीयम् उदाहरणं समासः राजपुरुषः राज्ञः पुरुषः राजपुरुषः तत् कः अर्थः राजसम्बन्धी पुरुष राजसम्बन्ध्य भिन्नः पुरुषः राजपुरुषः इति समासात् किं भवति राजपुरुषत्वं त्वप्रत्यये कुल राजपुरुषत्वं तत्र कः अर्थः स्वस्वामिभावसम्बन्धः त्वप्रत्ययार्थः भवति एवञ्च कृत् तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन भवति सर्वत्र सम्बन्धाभिधानं भावप्रत्ययेन त्वप्रत्ययेन भवति कान् त्यक्त्वा रूढिशब्दान् अभिन्नरूपशब्दान् अव्यभिचरितशब्दान् वर्जयित्वा अत्र त्रिषु स्थलेषु सम्बन्धः न भवति प्रत्ययस्य सम्बन्धाभिधानं नास्ति प्रत्ययस्य तत्र किमस्ति तर्हि तत्रापि भावप्रत्ययः भवति रूढिशब्दात् भावप्रत्ययः भवति एवम् अव्यभिचरितशब्दात् भावप्रत्ययः भवति एवं अभिन्नरूपशब्दादपि भावप्रत्ययः भवति परन्तु अत्र कृदन्तात् यः भावप्रत्ययः तद्धितान्तात् यः भावप्रत्ययः समासात् यः भावप्रत्ययः भवति तत्र सम्बन्धरूपार्थं बोधयति तथा अत्र सम्बन्धं न बोधयति तर्हि किं बोधयति तद् वक्तव्यं खलु तदपि वदति इदानीं मूलं पश्यन्तु वस्तुतः कृत्तद्धितसम्बन्धेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन इति किं वाक्यं वा परिभाषा वा वार्तिकं वा किम् इति संशयः तत्र मीमांसकाः किं चिन्तयन्ति वार्तिकम् इति मीमांसकाः चिन्तयन्ति तद् अयुक्तम् इति हरिः ब्रवीति एवं पश्यन्तु सर्वत्रापि भर्तृहरेः आशयः एवं न वा अभेदेकत्वसङ्ख्यायामपि भर्तृहरेः श्लोकः सर्वत्र भर्तृहरेः अभिप्रायः अतः व्याकरणशास्त्रे भर्तृहरेः योगदानं बहु अस्ति एवं पश्यन्तु
కృత్తద్ధిత సమాసేభ్యో మతభేద నిబంధనం త్వతలోః అర్థకథనం టీకాయాం కృతం. టీకా నామ వ్యాఖ్యానం. కస్య వాక్యపదీయమస్తి ఖలు. వాక్యపదీయం నామ కథం విగ్రహవాక్యం. వాక్యపదే వాక్యప్తే తే అధికృత్య కృతే గ్రంథే ఇత్యర్థే ఛప్రత్యయే చస్య ఈయాదేశే వాక్యపదీయం. తత్ర అన్యః ప్రశ్నः ఉక్తः. పదశబ్దः పూర్వం ప్రయోక్తవ్యः ఖలు इत्युक्ते तर्हि वाक्यशब्दस्य कथं पूर्वप्रयोगः इति चेत् अभ्यर्हितत्वात् वाक्यस्य मनसि स्थापनीयम्. एवञ्च वाक्यपदीयस्य कर्ता भवति भर्तृहरिः. तेनेव एकं व्याख्यानं विरचितं टीका. तत्र किं लिखितं? त्वतलोः अर्थकथनं टीकायां हरिणा कृतं. नाम तस्य भावस्त्वतलो इति सूत्रमस्ति तद्धितेषु. प्रकृतिजन्यबोधे प्रकारीभूतः भावः. तत्र भावशब्दार्थः कः? प्रकृतिजन्यबोधे प्रकारीभूतः भावः इति. एतत् अत्रैव भवति. अनन्तरं प्रिण्टौट् स्वीकुर्वन्तु. अत्रैव भवति खलु. आवश्यकं चेत् प्रिण्टौट् स्वीकुर्वन्तु. त्वप्रत्ययस्य त्वल्प्रत्ययस्य कः अर्थः इति टीकायां नाम वाक्यपदीयस्य टीकायामेव स्वयं हरिणा कृतम्. वृत्तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन मतभेद निबन्धनं त्वतलोः अर्थकथनं टीकायां केन कृतं? हरिणा. ततलोः अर्थकथनं टीकायां हरिणा कृतं. तर्हि किं वचनमिति? वृत्तद्धित समासेभ्यः सम्बन्धाभिधानं केन भवति? भावप्रत्ययेन. वचनमेव अस्ति खलु. वृत्तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन. भावप्रत्ययः कः? त्वप्रत्ययः. वृत्तद्धित समासेभ्यः सम्बन्धाभिधानं केन भवति? केन प्रत्ययेन? भावप्रत्ययेन भवति. अन्यत्र रूढ्यभिन्न रूप अव्यभिचरित सम्बन्धेभ्यः इति वार्तिकवचनम् इति मीमांसकादीनां भ्रमम् अपाकुर्वन्नाह. इदं वार्तिकं भवति इति मीमांसकानां भ्रमः अस्ति. अतः स च भ्रमः अयुक्तः इति वदन् टीकायां हरिणा कृतम्. कुत्र? भर्तृहरिणा महाभाष्यटीकायाम् इत्यर्थः. त्वतलोरर्थकथनमित्यस्ति. त्वतलोः इत्युक्ते तस्य भावस्त्वतलौ. तस्य भावः त्वा तल् द्वौ प्रत्ययो विहितौ. नाम द्वयोरेव भावार्थकत्वं वा? इतोपि प्रत्ययाः सन्ति. भावे विहिताः प्रत्ययाः सन्ति. शय् इत्यादयः सन्ति. इत्युक्ते त्वतलोरिति भावप्रत्ययमात्र उपलक्षणम्. उपलक्षणं नाम वक्तव्यस्य एकदेशकथनं. न केवलं त्वप्रत्ययः त्वल्प्रत्ययः न, इतोपि ये भावे प्रत्यया विहिताः तेषामपि ग्रहणं भवति. एवञ्च इदानीं कृदन्तस्य उदाहरणं पाचकत्वम्, औपगवत्वं, राजपुरुषत्वम् इत्यस्ति. तत्र द्वितीयं वाक्यं किमस्ति? रूढ्यभिन्न अव्यभिचरित सम्बन्धान् विना. रूढि अव्यभिचरित सम्बन्धान् विना इत्यस्ति. तत्र रूढि शब्दः, अव्यभिचरित सम्बन्धः, अव्यभिचरित शब्दः शब्दः. तदा अनन्तरमस्ति वा? अनन्तरमस्ति. अत्र एका अस्ति. समासादो शक्तिः कल्प्यमाना राजादिसम्बन्धविशिष्टे कल्प्यते इत्युक्तं. तदा च तदुत्तरभावप्रत्ययः सम्बन्धं वदति इत्यर्थः. समासादो शक्तिः कल्प्यमाना. समासादो शक्तिरस्ति. समासे शक्तिरस्ति. समासे शक्तिरस्ति वा न वा इति विचारः प्रवृत्तः. समासे शक्तिम् अङ्गीकुर्वन्ति वैयाकरणाः. कुतः? एकार्थीभावः अस्ति कृतः. एकार्थीभावः अस्ति कृत्वा.
पृथक् उपस्थितानां पदानां समुदायशक्त्या विशिष्टार्थबोधकत्वमस्ति इति कृत्वा तत्र समासे शक्तिः अङ्गीकृता वर्तते। एवञ्च रूढ्यभिन्न स्वरूप अव्यभिचरित सम्बन्ध भिन्न कृदन्त तद्धितान्त समास प्रकृतिक त्वादि प्रत्ययैः सम्बन्धाभिधानमिति प्रकृतवाक्यार्थः। प्रकृतवाक्यं नाम कृत्तद्धित समासेभ्यः सम्बन्धाभिधानं भाव प्रत्ययेन अन्यत्र रूढ्यभिन्न अव्यभिचरित शब्दान् विना। तद्वाक्यस्य कः अर्थः? रूढि अभिन्न स्वरूप अव्यभिचरित संबंध भिन्न। संबंध भिन्ना के कृदंत तद्धितांत समास प्रकृतिकाः। समास प्रकृत त्वादि प्रत्ययैः किम् अभिधीयते? संबंधः। संबंधाभिधानमिति प्रकृतस्य वाक्यार्थः। अत्र समासादि वृत्तौ शक्तिः इत्यस्ति खलु। तत्र समासे शक्तिः अस्ति। तत्र एका कारिका अस्ति। समासे खलु भिन्नेव शक्तिः पङ्कजशब्दवद्यस्ति खलु। अनन्तरम् एका कारिका वर्तते जहत्स्वार्थे देवृत्ते पुनस्त्रिधा भेदः संसर्गः उभयं वेति वाच्यव्यवस्थिते इत्यस्ति। तत्र पक्षत्रयं भेदः समासवाच्यः एवं संसर्गः भेदसंसर्गो इति पक्षत्रयं भेदः संसर्गः उभयं वेति वाच्यव्यवस्थिते इति समासादिवृत्तो पक्षत्रयं भेदः समासवाच्यः एवं संसर्गः एवं भेदसंसर्गौ इति। तर्हि पक्षत्रये कथम् अर्थः भवति इति चेत् भेदस्य वाच्यत्वे अराजकीयभेदवान् इति बोधः। यदि संसर्गस्य वाच्यत्वे राजकीयसम्बन्धवान् इति बोधः। भेदः संसर्गः उभयत्र उभयवाच्यत्वे अराजकीयभेदवान् राजकीयसम्बन्धवांश्च इत्यर्थः बोधः भवति। तथा च भेदमात्रस्य वाच्यत्वे इदं न सम्भवति इति कृत्वा अराजकीयवान् इति बोधे सम्बन्धः न प्रतीयते। अतः अराजकीयवान् इति बोधे सम्बन्धस्य प्रतीतिः न भवति। तदेव समासादो शक्तिः कल्प्यमाना राजादिसम्बन्धविशिष्टे कल्प्यते इत्युक्तम्। तथा च तदुत्तरभावप्रत्ययः सम्बन्धं वदति इत्यर्थः। पश्यन्तु, एतदपि भेदः संसर्गः उभयं वा इति उक्तेषु पक्षेषु भेदपक्षे न सम्भवति इत्याह मतभेदेन। कुतः राजकीयवान् इत्यत्र इति यः बोधः अस्ति तत्र सम्बन्धस्य प्रतीतिरेव नास्ति। अतः तत्र न सम्भवति। इदानीं कृदन्तस्य उदाहरणं किं? पाचकत्वं। तद्धितान्तस्य उदाहरणम् औपगवत्वं। समासस्य राजपुरुषत्वम् इति तु सिद्धमस्ति। अत्र तद्धितान्तस्य उदाहरणम् औपगवत्वम् इत्युक्तं खलु। तत्तु सम्भवति वा न वा इति संशयः। तदुदाहरणं न सम्भवति। कुतः इति चेत् वह्निमानय इत्युक्तम्। वह्निम् आनय, उष्णं वह्निम् आनय इति वक्तुं शक्यते वा? कुतः? वह्निः सर्वदा उष्ण एव भवति। वह्निः उष्णत्वं कदापि न व्यभिचरति एव न वा? एवं एत्येधत्यूट्सु सूत्रमस्ति खलु। एजादिः यः एधधातुः नाम एचीत्यनुवर्तते, अनुवर्तमानं एचीति पदं एधधातोः विशेषणं भवति वा न वा? एकः न्यायः अस्ति, सम्भवव्यभिचाराभ्यां स्याद् विशेषणम् अर्थवत्। कः न्यायः? सम्भवव्यभिचाराभ्यां विशेषणम् अर्थवत्। नाम सम्भवसत्त्वे व्यभिचारसत्त्वे एव विशेषणम् अर्थवत् भवति। इदानीम् अहं वदामि, भोः तत्र कश्चन देवदत्तः अस्ति, तम् आनय इति वदामि। अयं गच्छति, अयं गत्वा पुनः आगमिष्यति, एवं तिष्ठति। किं भो, देवदत्तमानय इति भवन्तः उक्तवन्तः,
तत्र द्वौ देवदत्तौ स्तः अथवा त्रयः देवदत्ताः सन्ति तर्हि कथमम् आनयामि इति चेत् मया किं क्रियते किञ्चित् विशेषणं दीयते एवं न वा तत्र एकम् आपणं भवति आपणे इदं वस्तु लभ्यते तद् आनेतव्यम् इत्युच्यते परन्तु समानाकारतया आपणद्वयं भवति एवं न वा रामा एलेक्ट्रिकल्स् तर्हि कुत्र आनयामि इत्युक्ते अपरस्मिन् आपणे कश्चन लघुमूर्तिः भवति अतः देवतामूर्तिः भवति इत्युच्यते वा न वा तद्वदेव तत्र देवदत्ताः सन्ति तर्हि कथमः देवदत्तः आनेतव्यः इत्युक्ते विशेषणं वदामि श्वेतं देवदत्तम् आनय एवं वा अतः इतरेषां व्यावृत्तिः एवमेव वह्निम् आनय इत्युक्ते उष्णवह्निम् आनय इति कथनस्य आवश्यकता नास्ति वह्निः उष्णत्वं कदापि न व्यभिचरति एवमेव एजादिः एतधातुः एजादिरेव खलु एतधातुः एजादित्वं कदापि न व्यभिचरति सम्भवव्यभिचाराभ्यां स्याद् विशेषणम् अर्थवतो इत्यस्ति तर्हि अत्र औपगवत्वम् इत्यस्ति खलु तत्र उपगोः अपत्यम् औपगवः तत्र कः सम्बन्धः प्रतीयते अपत्यापत्यभावसम्बन्धः नाम जन्यजनकभावसम्बन्धः विग्रहवाक्यं किमुच्यते उपगोः अपत्यम् औपगवः इत्युक्ते जन्यजनकभावसम्बन्धः कदापि व्यभिचरति वा कदापि न व्यभिचरति तर्हि अव्यभिचरितसम्बन्धेभ्यः इत्यस्य इदं न भवति तद्धितान्तस्य इदम् उदाहरणं भवितुं नार्हति रूढि अभिन्न अव्यभिचरित शब्दान् विना इदं कदापि सम्बन्धः न व्यभिचरति एव न वा पितरं विना कथं तस्य उत्पत्तिः भवति अतः इदम् उदाहरणं कथं युज्यते अतः अन्यत् उदाहरणं दातव्यम् अयम् अव्यभिचरितसम्बन्धः अस्ति यदा वह्निः उष्णत्वं न व्यभिचरति सर्वदा उष्ण एव भवति एवम् अवगतं वा तत्र पश्यन्तु औपगवस्य भावः औपगवत्वम् औपगवशब्दात् नाम उपगुशब्द औपगवः इति जातं तस्मात् तस्य भावस्तुतोलसूत्रेण तप्रत्ययः भवति भावे औपगवत्वम् तर्हि भावः नाम कः इत्युक्तं प्रकृतिजन्यबोधे प्रकारीभूतः भावः तस्य भावस्तुतोल इति सूत्रं तद्धितप्रकरणे भवति तत्र अयं भावपदार्थः लिखितः प्रकृतिजन्यबोधे प्रकारीभूतः भावः भवति नाम त्वप्रत्ययस्य वा त्वप्रत्ययः अस्ति त्वल्प्रत्ययः अस्ति अतः त्वप्रत्ययस्य वा त्वल्प्रत्ययस्य वा या प्रकृतिः तेन औपगवत्वम् इत्यस्ति तत्र त्वप्रत्ययस्य या प्रकृतिः औपगव एव न वा तत्त्वादिप्रत्ययविधान अवधिभूतः शब्दः त्वादिप्रत्ययः कस्मात् क्रियते औपगवा इत्यस्मात् क्रियते त्वतलादेः प्रत्ययस्य या प्रकृतिः नाम त्वादिप्रत्ययविधान अवधिभूतः शब्दः नाम पाचकशब्दः एवं औपगवशब्दः राजपुरुषशब्दः तादृशशब्दजन्यः यः बोधः तत्र प्रकारतया विशेषणतया प्रतीयमानः अर्थः भवति भावः तर्हि औपगवः इत्यत्र कः प्रत्ययः अण्प्रत्ययः उपगोः अपत्यम् औपगवः कः सम्बन्धः जन्यजनकभावसम्बन्धः प्रतीयते उपगुः भवति जनकः अपत्यं जन्यं भवति जन्ये जन्यता अस्ति एवं न वा जन्ये जन्यः कः जन्यजनकभावः जन्यः कः पुत्रः जनकः कः पिता खलु जन्ये जन्यता वर्तते जनके जनकता वर्तते इति कृत्वा अयमेव जन्यजनकभावसम्बन्धः एवमेव सेव्यः सेव्यसेवकभावसम्बन्धः एवं षष्ट्यर्थाः सन्ति खलु षष्ट्यर्थाः कति
एकशतं षष्ट्यर्थाः सन्ति तत्तु इदानीं नोपलभ्यन्ते एवम् अतः जन्ये जन्यता वर्तते जनके जनकता अस्ति इति कृत्वा अयमेव जन्यजनकभावसम्बन्धः इदानीं कुरुत् तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन इति एकं वाक्यं रूढि शब्दान् अभिन्न रूप शब्दान् अव्यभिचरित शब्दान् विना अव्यभिचरित शब्दस्य औपगवः इति उदाहरणं भवितुं नार्हति कुतः तद्धितान्तस्य उपगवपत्ये उपगोः अपत्यमित्यर्थे जन्यजनकभावः नास्तीत्यभावः कदापि नायाति एवं न वा जन्यजनकभावः नास्तीत्यभावः कदाप्यायाति वा कदापि नायाति तर्हि कुतः अत्यन्ताभावः उत्तरां न भवत्येव तर्हि तद्धितान्तस्य इदम् उदाहरणं भवितुमर्हति वा न वा एवम् अवगतम् अतः उपगवपत्ये जन्यजनकभावः नास्तीत्यभावः कदापि न अयम् अत्यन्ताभावः सुतरां न भवति तर्हि किम् उदाहरणं दातव्यम् इति चेत् सत्सत्तयोः सम्बन्धः कदापि न व्यभिचरति सत् सत्ता नाम सत्सत्ता नाम उत्पत्ति आरभ्य अंतिम पर्यन्तं यत् तिष्ठति सत्सत्ता सत्सत्तयोः सम्बन्धः कदापि न व्यभिचरति तथापि तथा अपत्यापत्यवतोः सम्बन्धः कदापि न व्यभिचरति एवम् अतः अव्यभिचरित सम्बन्धस्य उदाहरणम् इदं भवितुं नार्हति अन्यत् दातव्यम् उदाहरणं किम् ऐन्द्री आक्षिकः ऐन्द्री चिन्तितं खलु इन्द्रस्य इन्द्रो देवता अस्य ऐन्द्री इति उदाहरणं दातव्यम् एवम् आक्षिकः अक्षशब्दात् ठक् प्रत्यये आक्षिकः इति नाम अन्यतद्धितः दातव्यः अतः उपगोः अपत्यम् औपगवः इति उदाहरणं तु भवितुं नार्हति अव्यभिचरित नाम कुरुत्तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन अन्यत्र रूढ्यभिन्न अव्यभिचरित शब्द अन्यः अर्थः अर्थान्तरम् कुत्र इदं वक्तव्यम् अन्यः अर्थः अर्थान्तरमिति नाम तद्धितान्तस्य उदाहरणं दत्तम् औपगवः इति तत्स्थले अर्थान्तरस्य उदाहरणं दातव्यम् अर्थान्तरं नाम अन्यः अर्थः अर्थान्तरम् इदानीं किमुदाहरणं दत्तं तद्धितस्य अस्माभिः औपगवः नाम कस्मिन् अर्थे अपत्यार्थे अतः अपत्यभिन्नार्थे उदाहरणं दातव्यम् तत्र कदापि जन्यजनकभावसम्बन्धः कदापि न व्यभिचरति अतः अपत्यभिन्नः अर्थः दातव्यः किम् अपत्यभिन्नः अर्थः तथा च देवतार्थकतद्धितान्तात् भावप्रत्यये ऐन्द्रत्वम् नाम इन्द्रो देवता अस्य ऐन्द्रं हविः ऐन्द्री इन्द्राभिन्न देवता सम्बन्धः इति बोधः तथा च अस्य अव्यभिचरितपदेन न सङ्ग्रहः इदानीं मूलं पश्यन्तु एतदपि भेदः संसर्गः उभयं वा इत्युक्तेषु पक्षेषु भेदपक्षे न संभवति इत्याह मतभेदेन पक्षभेदेनेत्यर्थः एवञ्च राजपुरुषत्वम् औपगवत्वं पक्तृत्वमित्यादौ स्वस्वामी भावः अपत्यापत्यवत् सम्बन्धः क्रियाकारक भाव सम्बन्धः इत्यन्वयबोधः एतावत्पर्यन्तं कृत्तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन इत्यस्य व्याख्यानम् एवम् अवगतं वा पुनः एकवारं वदामि शृण्वन्तु पुनः वक्तव्यं खलु कृत्तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन इति वचनम् अनन्तरवाक्यं किमस्ति
अन्यत्र रूढ्यभिन्न अव्यभिचरित संबंधेभ्यः नाम रूढिशब्दान् अभिन्न रूप शब्दान् अव्यभिचरित शब्दान् वर्जयित्वा कृत् तद्धित समासेभ्यः संबन्धाभिधानं केन भवति भावप्रत्ययेन भवति केन सूत्रेण भावप्रत्ययविधायक सूत्रं किं तस्य भावस्त्वतलौ भावो नाम प्रकृतिजन्यबोधे प्रकारीभूतः भावः भवति नाम त्वप्रत्ययः त्वल्प्रत्ययः द्वावेव अत्र श्रूयते खलु द्वयोरेव श्रवणमस्ति खलु तर्हि इतरेषां प्रत्ययानां सम्बन्धार्थकत्वं नास्ति वा इत्युक्ते इतरेषां प्रत्ययानामपि सम्बन्धार्थकत्वम् अस्ति तद् उपलक्षणं नाम वक्तव्यस्य एकदेशकथनमिति कृत्वा इतरेषामपि सम्बन्धबोधकत्वं वर्तते तर्हि कृदन्तस्य उदाहरणं किं पाचकः तद्धितान्तस्य उदाहरणं किम् औपगवः समासस्य उदाहरणं किं राजपुरुषः तस्मात् यः भावप्रत्ययः भवति राजपुरुषत्वम् औपगवत्वं पक्तृत्वम् इत्यादौ कः राजपुरुषत्वम् इत्यनेन कः सम्बन्धः स्वस्वामिभावसम्बन्धः एवम् औपगवत्वम् इत्यत्र अपत्यापत्यवत् सम्बन्धः नाम जन्यजनकभावसम्बन्धः पाचकः इत्यत्र क्रियाकारकभावसम्बन्धः इति अन्वयबोधः भवति एतावत्पर्यन्तम् अवगतम् एतावत्पर्यन्तं पठतु नाम तत्र कथं पठनीयम् इत्युक्ते यः भावं मनसि कृत्वा आनन्देन अवगतमिति आनन्देन पठनीयम् अवगतं वा पाचकः अस्ति कथं श्रद्धया कर्तव्यं खलु यदच्चं लवणं स्थापयति इदं स्थापयति सम्यक् न भवति श्रद्धया करोति चेत् तत्र आनन्दः भवति तथा भावार्थं मनसि संस्थाप्य पठ्यते चेत् ओहो अस्माकं तु ज्ञानम् आगतं पङ्क्तिशः छित्त्वा चेत् सम्यक् भवति पश्यतु भाव प्रत्ययार्थम आह कृतधित समासेभ्यो मतभेद निबंधनम त्वतलोरर्थ कथनं टीकायां हरिणा कृतम् कृतधित समासेभ्यः संबंधाभिधानं भाव प्रत्ययेन अन्यत्र रूढि अभिन्न रूप अव्यभिचरित संबंधेभ्यः तत्र एवं स्थापनं कृतधित समासेभ्यः संबंधाभिधानं भाव प्रत्ययेन सर्वे एवमेव वदन्ति अन्यत्र रूढ्य भिन्न रूप अभ्यभिजित संबंधेभ्यः इति वाक्यं न वदन्ति यदि कुत्रापि भवन्तः गच्छन्ति इंटर्व्यू मध्ये गच्छन्ति कश्चन पृच्छति एवमेव अस्ति वा वाक्यम् इति चेत् एवमस्ति इति ओ अयं पठितवान् अवगतं वा तदर्थम् अस्माभिः पुनः पुनः पठनीयम् कृतधित संबंधेभ्यः समासाभिधानं भावप्रत्ययेन मादृशः कश्चन एवमेव अस्ति वा इतोपि अस्ति वा इति चेत् ओ अयम् अधीतवान् इति इम्प्रेस् भवति खलु तथा अतः कथनसमये सस्पेन्स् रूपेण वक्तव्यं भावप्रत्ययेन अश्वत्थामा हतः कुञ्जरः एवं न वा अतः एवं करणेन इम्प्रेस् कृतधित समासेभ्यः संबंधाभिधानं भावप्रत्ययेन अन्यत्र रूढ्य भिन्न रूपाव्यभिचरित संबंधेभ्यः इति वार्तिकवचनम् इति मीमांसकादीनां भ्रमम् अपाकुर्वन् आह टीकायाम् इति भर्तृहरिणा महाभाष्य टीकायाम् इत्यर्थः त्वतलोरिति भावप्रत्यय मात्रोपलक्षणम् अयम् अर्थः समासादौ शक्तिः कल्प्यमाना राजादि संबंध विशिष्टे कल्प्यते इत्युक्तम् तथा च तदुत्तर भाव प्रत्ययः संबंधं वदति इत्यर्थः एतदपि भेदः संसर्गः उभयं वा इति उक्तेषु पक्षेषु भेदपक्षे न संभवति इत्यत आह मतभेदेति पक्षभेदेन इत्यर्थः एवञ्च राजपुरुषत्वम् औपगवत्वं पक्तृत्वम् इत्यादौ स्वस्वामिभावसम्बन्धः अपत्यापत्यवत् सम्बन्धः क्रियाकारकभावसम्बन्धः इति अन्वयबोधः
औपगवादव व्यभिचरित संबंधे तु अर्थांतर वृत्तिः तद्धित उदाहार्यः दामोदरत्वं न न न तद् अन्यः विषयः एतावत्पर्यन्तम् एतावत्पर्यन्तं पठतु फस्ट् स्लैड् भावपुत्तयर्थम आह पठतु पठामि न किं पठितं भावपुत्तयर्थम आह कित्तद्धित समासेभ्यः मतभेद निबंधनं त्वतलोः अर्थकथनं टीकायां हरिणा कृतम् कित्तद्धित समासेभ्यः संबंधाभिना कित्तद्धित समासेभ्यः संबंधाभिधानं भावपुत्तयेन अन्यत्र रूढ़ भिन्न रूप व्यभिचार संबंधे रूप भिन्न रूप रूढ़ी अभिन्न रूप अभ्यभिचरित संबंधेभ्यः इति वार्तिक वचनम इति मीमांसकादीनां भ्रमम् अपकुर्वन् न आह टीकायाम् इति भर्तृहरिणा महाभाष्य टीकायाम् इत्यर्थः ततलोः इति भावपुत्तय मात्र उपलक्षणम् नाम उपलक्षणं वचनस्य एकदेशकथनं वक्तव्यस्य एकदेशकथनम् अयम् अर्थः समासादौ शोक्तिः कल्प्यमान राजादि संबंध विशिष्टे कल्प्यते इत्युक्तम् संबंधं वदति इत्यर्थः एतदपि भेदः व्युक्तेषु पक्षे न संभवति इत्यतः आह मतभेद इति मोक्षभेदेन इत्यर्थः एवं च राजपुरुषत्वम् औपगवत्वं भोक्तृत्वम् इत्यादौ स्वस्वामी भाव संबंधः अपत्यपत्व संबंधः क्रियाकारक भाव संबंधः इति अन्वयो बोधः अनन्तरम् औपगवादौ अव्यभिचरित संबंधे तु अर्थांतर वृत्तिः तद्धितः उदाहरणं पश्यन्तु एतावत्पर्यन्तं यः भागः इदानीम् अधीतः तावत्पर्यन्तं भवान् पठतु के विषयाः आगताः इति वितज्य समासेभ्यः संबंधाभिधानं भावप्रत्ययेन भवति अन्यत्र तु रूढ्यभिन्न रूप अव्यभिचरित संबंधेभ्यः इति वाक्यपठनमस्ति तेन कृतदितपदं तदन्तपरमस्ति तत्पठतु कृदन्तात् तद्धितान्तात् समासाच्च परः क्रियमाणः भावार्थकप्रत्ययः सम्बन्धम् अभिददाति रूढेः अभिन्नरूपात् अव्यभिचरितसम्बन्धेभ्यश्च अन्यत्र सम्बन्धः एव भावप्रत्ययार्थः इति कृदन्तेभ्यः विहितेन तद्धितान्तेभ्यः विहितेन समासेभ्यः विहितेन भावप्रत्ययेन सम्बन्धाविधानं प्रकारतया संसर्गतया वा भासमानस्य संबंधस्य अभिधानम् कृदन्तस्य उदाहरणं पाचकः अर्थात् पाकसम्बन्धी आश्रयः पक्तृत्वम् इत्यर्थः क्रियाकारकभावसम्बन्धः त्वार्थः तद्धितान्तस्य उदाहरणम् औपगवः अस्य अर्थः उपकुजन्यम् अपत्यम् अर्थात् औपगवत्वम् अपत्यापत्यवत् सम्बन्धः त्वार्थः समासस्य उदाहरणमस्ति राजपुरुषः अस्य अर्थः राजसम्बन्धी पुरुषः तथा च राजपुरुषः इति समासात् राजपुरुषत्वं स्वस्वामिभावसम्बन्धः इति त्वार्थः रूढ्यभिन्न स्वरूपाव्यभिचरितसम्बन्धभिन्न कृदन्त तद्धितान्त समास प्रकृतिकत्वादिप्रत्ययैः सम्बन्धाभिधानम् इति प्रकृतवाक्यार्थः
समासादिवृत्तौ मतत्रयम् अस्ति। तत्तु कारिका वक्तव्या। जहत् स्वार्थः जहत् स्वार्थे त्रिविति वृत्तिया भेद संसर्ग उभयं चेति वाच्य व्यवस्थिते। नाम समासविषये मतत्रयं भेदः मतत्रयं भेदः संसर्गः भेद संसर्गश्च त्रयम् भेद संसर्गौ भेदः समासवाच्यः संसर्गः भेद संसर्गौ भेदस्य वाच्यत्वे अराजकीय भेदवान् इति बोधः भवति च संसर्गस्य वाच्यत्वे राजकीय संबंधवान् इति बोधः उभयवाच्यत्वे तु अराजकीय भेदवान् राजकीय संबंधवांश्च इत्यर्थः तथा च भेदमात्रस्य वाच्यत्वे इदं न संभवति इति आशंका अराजकीयवान् इति बोधे संबंधस्य प्रतीतिः न भवति संबन्धः प्रतीतेः औपगवस्य भावः औपगवत्वम् औपगव शब्दात् तस्य भावस्त्वतलौ इति सूत्रेण त्वप्रत्ययः भावे अस्ति भावो नाम प्रकृतिजन्यबोधे प्रकारीभूतः त्वतलादेः प्रत्ययस्य या प्रकृतिः त्वादिप्रत्यय विधान अवधिभूतः शब्दः तादृशशब्दजन्यः यः बोधः तत्र प्रकारतया अर्थात् विशेषणतया प्रतीयमानः अर्थः भावः औपगवः इत्यत्र अण् प्रत्ययः अस्ति उपगोः अपत्यस्य जन्यजनकभावसम्बन्धः उपगुः जनकः अस्ति अपत्यं जन्यं जन्ये जन्यता जनके जनकता अयम् एव जन्यजनकभावः उपगुपपत्ये जन्यजनकभावः नास्ति इति अभावः कदापि नायाति अत्यन्ताभावात् सत्सत्तयोः सम्बन्धः कदापि न व्यभिचरति तथा अपत्यापत्यवतोः सम्बन्धः कदापि न व्यभिचरति अतः अव्यभिचरसम्बन्धस्य उदाहरणमस्ति ऐन्द्री आक्षिकः इत्यादि अन्यः अर्थः अर्थान्तरम् अपत्यभिन्नः अर्थः तथा च देवतार्थकथितान्तात् भावप्रत्यये ऐन्द्रत्वम् इन्द्राभिन्नदेवता सम्बन्धः इति बोधः तथा च अस्य अव्यभिचरितपदेन न आयाति रूढेः उदाहरणं न जातम् एतावत्पर्यन्तं कृत्तस्थितसम्बन्धेभ्यः अकृत्तस्थितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन इत्येतावत्पर्यन्तमेव जातं तत्र तद्धितान्तस्य उदाहरणं किं दत्तम् औपगवत्वं दत्तं परन्तु इदं न सम्भवति कुतः जन्यजनकभावसम्बन्धः कदापि न व्यभिचरति अतः तद्धितान्तस्य उदाहरणं भवितुं नार्हति अतः अन्यतद्धितार्थः नाम अर्थान्तरे यद् उदाहरणं वर्तते तद् दातव्यमिति कृत्वा ऐन्द्री तत्तु देवतार्थकप्रत्ययः इति दत्तं वर्तते सत्सत्तः तदपि भवति नाम कदापि सम्बन्धः न व्यभिचरति तदापि अव्यभिचरितसम्बन्धस्य उदाहरणं तदपि भवितुम् अर्हति तद् मूले एव आगच्छति एवञ्च इदानीं रूढिशब्दान् अभिन्नरूपशब्दान् अव्यभिचरितशब्दान् विना तत्र भावप्रत्ययः सम्बन्धं न वदति कृत्तद्धितसमासेभ्यः परः यः भावप्रत्ययः तत्रैव सम्बन्धं वदति अत्र विद्यमानः यः भावप्रत्ययः सम्बन्धं न वदति तर्हि रूढिशब्दस्य उदाहरणं किम् दामोदरत्वं कृष्णसर्पत्वं दामोदरः नाम नारायणः कल्पभेदेन नारायणः इति वक्तव्यम् कृष्णसर्पः कृष्णश्चासो सर्पः कृष्णसर्प अयं कः समासः कृष्णसर्पः इति कर्मधारे समासे किं भवति भेदः वा अभेदो वा अभेदः भवति नाम कृष्णः अन्यः न भवति सर्पः अन्यः न भवति मिलित्वैव भेदाभावः नीलोत्पलं नीलो घटः पार्थक्येन आनेतुं न शक्यते अतः कर्मधारे समासे सर्वदा अभेद एव भाति अतः दामोदरत्वं कृष्णसर्पत्वम् एवम् अभिन्नरूपस्य उदाहरणं किम् शुक्लः नाम शुक्लः गुणः अस्य अस्ति इति विग्रहः तत्र यः आगतं खलु तदस्यास्त्यस्मिन् इति मतुः इति सूत्रेण
मतु प्रत्ययः भवति। गुणवचनेभ्यो मतुबो लुगिष्टः इति वार्तिकमस्ति, तेन सूत्रेण मतु प्रत्ययस्य लुक् भवति। मतु प्रत्ययस्य लुकि सति किं भवति? शुक्लः इत्येव रूपम्। शुक्लः गुणः अस्यास्ति इत्यर्थे शुक्लशब्दात् शुक्ला इति प्रातिपदिकात् मतु प्रत्ययः कृतः। मतु प्रत्ययस्य लुकि सति किं रूपं भवति? शुक्ला। तद्धितान्तत्वात् प्रायोगिकसंज्ञा सुप्रत्यये कृते शुक्लः। पूर्वं शुक्ला प्रातिपदिकं, प्रत्ययः कृतः, अनन्तरं शुक्लः इत्येव रूपम्। एवं तथा च द्रव्यसामानाधिकरण्येन प्रयोगः निर्बाधः शुक्लः घटः इति। यदा केवलः नाम केवलः शुक्लशब्दः यदा गुणे भवति, केवलशुक्लशब्दः गुणे भवति, तद्धितान्तः शुक्लशब्दः गुणिनि भवति। गुणे गुणिनि केवलशुक्लशब्दः अस्ति नाम शुक्लवर्णः गुणवाचकः गुणे भवति। तद्धितान्तः शुक्लशब्दः गुणिनि भवति। अतः गुणिनि भवति इति कृत्वा द्वावपि शब्दौ समानानुपूर्वीकौ। यत्र शुक्लशब्दः वर्तते गुणवाचकः, एवं तद्धितान्तः शुक्लशब्दः यः वर्तते सोऽपि समानानुपूर्वीकौ। अवगतं वा? गुणे विद्यमानः शुक्लशब्दः गुणिनि विद्यमानः शुक्लशब्दश्च समानाकारकतया वर्तते। एवं न वा? केवलः शुक्लशब्दः गुणे, तद्धितान्तः शुक्लशब्दे गुणिनि च समान आनुपूर्वीकौ। शुक्लः शुक्लः एकः तद्धितान्तः। अतः गुणे गुणिनि समान आनुपूर्वीकत्वेन शुक्लादिशब्दानाम् अभिन्नरूपत्वं बोध्यं। नाम न भिन्नः अभिन्नः, भिन्नरूपत्वं नास्ति, समानरूपत्वमेव अस्ति। अवगतं वा? गुणे विद्यमानः शुक्लशब्दः शुक्लः, गुणिनि तद्धितान्तः यः शुक्लशब्दः तोपि शुक्ल एव। अतः उभयोरपि गुणे विद्यमानः शुक्लशब्दः गुणिनि विद्यमानः तद्धितान्तः शुक्लशब्दोऽपि समानाकारकतया वर्तते इति कृत्वा भिन्नः नास्ति, अभिन्नः, अभिन्नरूपत्वं तत्र वर्तते इति कृत्वा अभिन्नरूपत्वस्य उदाहरणम् इदं बोध्यम्। अवगतम्? अभिन्नं रूपम् आनुपूर्वी गुणे गुणिनि च बोधनीये। आनुपूर्वी नाम कः? वर्णक्रमः। राम इत्यस्ति, कति वर्णाः सन्ति? ऋ आ मु आ। आनुपूर्वी नाम क्रमः। अतः अभिन्नं रूपम् आनुपूर्वी गुणे गुणिनि च वर्तते इति कृत्वा अभिन्न इस्य उदाहरणं शुक्लः, शुक्लत्वम्। रूढेः उदाहरणं दामोदरत्वं कृष्णशर्पत्वम्, अभिन्नस्य उदाहरणं शुक्लः शुक्लत्वम् इति। अव्यभिचरितसम्बन्धस्य उदाहरणं किं? सत्ता। अव्यभिचरितसम्बन्धस्य उदाहरणं किं? सत्ता। सतोः भावः सत्ता, सतोः भावः सत्ता भवति। सत्ता इति रूपं कथं सिद्ध्यति? असधातुः, असभुवि इति धातुरस्ति खलु, तस्मात् शत्रुप्रत्ययः कृतः। तस्मात् शत्रुप्रत्यये, शत्रुप्रत्यये किमवशिष्यते? त्। अ स त् इत्यस्ति, अकारस्य लोपः। सत्, तस्मात् भावप्रत्यये सत्ता। एवं सत्शब्दः निष्पन्नः। अर्थः कः? सत्तावान्। सद्वस्तु कदापि सत्ता संबंधं न जहाति। सद्वस्तु सत्ता संबंधं कदापि न त्यजति, न व्यभिचरति, न त्यजति च। अतः तस्मात् भावप्रत्यये कृते सत्ता, सत्तात्वम्। एवं तस्मात् येभ्यः, तर्हि अत्र रूढि अभिन्न अव्यभिचरित संबन्धान् विना इत्युक्तम्। अत्रापि भावप्रत्ययः अस्ति। अत्र भावप्रत्ययेन कः अर्थः बोध्यते चेत् येभ्यः भावप्रत्ययेन जातिरेव अभिधीयते। कृष्णसर्पत्वं जातिः। कृष्णसर्पः नाम सर्पः, तस्य नाम आङ्ग्ले किमुच्यते? वासुकी, वासुकिः नाम कोब्रा, जातिः। एवं न? अतः रूढेः उदाहरणं
दामोदरत्वं कृष्णसर्पत्वम् अभिन्नरूपस्य उदाहरणं शुक्लः शुक्लः गुणः अस्यास्ति इति विग्रहे तदस्यास्त्यस्मिन् इति मधुभिः सूत्रेण मतुप्रत्यये गुणवचनेभ्यो मतुबोलगिष्टः सूत्रेण तस्य मतुप्रत्ययस्य लुकि शुक्लः इत्येव रूपं भवति। केवलः शुक्लशब्दः गुणे भवति तद्धितान्तः नाम मतुप्रत्ययस्य लुकि सति यद् रूपं निष्पन्नं शुक्लशब्दः इति रूपं निष्पन्नं तद् गुणिनि भवति। अतः गुणे गुणिनि च समान आनपूर्वीको द्वावपि शब्दौ। अतः गुणे गुणिनि समान आनपूर्वीकत्वेन शुक्लादिशब्दानाम् अभिन्नरूपत्वं भिन्नं रूपं नास्ति। अतः अभिन्नरूपस्य उदाहरणं शुक्लः। अभ्यभिचरितसम्बन्धस्य उदाहरणं सतो भावः सत्ता। एवम् अवगतं खलु? इदानीं मूलं पश्यन्तु। दामोदरत्वं कृष्णसर्पत्वमित्यादौ जातिविशेषबोधात् आह अन्यत्र। दामोदरत्वमित्यत्र भावप्रत्ययेन जातिः बोध्यते। कृष्णसर्पत्वम् इत्यत्रापि त्वप्रत्ययेन जातिरेव बोध्यते। रूढेः अभिन्नरूपात् अव्यभिचरितसम्बन्धेभ्यश्च अन्यत्र इत्यर्थः। नाम प्रथमं यदुक्तं तस्य व्याख्यानम् इदानीं करोति। रूढेः अभिन्नरूपात् अव्यभिचरितसम्बन्धेभ्यश्च अन्यत्र अर्थः। रूढिरुक्ता रूढिशब्दानाम् उदाहरणं तु उक्तमेव। द्वितीयं यथा शुक्लत्वं नाम शुक्लत्वं कस्य अभिन्नरूपस्य उदाहरणं शुक्लत्वं भवति। अत्र तदस्यास्त्यस्मिन्निति मतुपः गुणवचनेभ्यो मतुपो लुगिष्टः इति लुप्तत्वात् कस्य मतुप्रत्ययस्य लुप्तत्वं नाम शुक्लः अस्यास्ति इत्यर्थे शुक्लशब्दात् तदस्यास्त्यस्मिन्निति मतुसूत्रेण मतुप्रत्यये गुणवचनेभ्यो मतुपो लुगिष्टः सूत्रेण तस्य मतुप्रत्ययस्य लुकि सति लुप्तत्वात् तद्धितान्तत्वेपि नाम इदानीं शुक्लशब्दः तद्धितान्तः प्रत्ययः लुप्तश्चेदपि प्रत्ययलोपे प्रत्ययलक्षणेन तद्धितान्तः भवति इति कृत्वा घटः शुक्लः इत्यभेदप्रत्ययात् गुणस्यैव प्रकारत्वेन भानं जायते इति अभिन्नरूपस्य उदाहरणं शुक्लः। तृतीयमस्ति अव्यभिचरितसम्बन्धः। तृतीये सतो भावः सत्ता। सतो भावः सत्ता असधातोः चतुर्प्रत्यये सत्शब्दः निष्पन्नः सत्ता। सद्वस्तु कदापि सत्ता संबंधं न जहाति। अतः दामोदरत्वं कृष्णसर्पत्वं शुक्लत्वं सत्तात्वम् इत्यत्र सर्वत्र विद्यमानः भावप्रत्ययः संबंधं न वदति। किं वदति? जातिमेव वदति। अतः अत्र जातावेव प्रत्ययः इति दिक्। अत्र सर्वत्रापि जातावेव प्रत्ययः भवति। इदानीं प्रश्नः वृत्तस्थितसमासेभ्यः सम्बन्धानं भावप्रत्ययेन इत्यस्ति खलु। तत्र भावप्रत्ययेन सम्बन्धः बोध्यते इत्युक्तम्। इदानीं दण्डी इत्यस्ति। दण्डः अस्यास्ति इति दण्डी। तत्र दण्डी इत्यत्र मीमांसकानां मते दण्डित्वं दण्डी इति रूपम् अस्ति। तत्र त्वप्रत्यये कृते किं रूपं? दण्डित्वम्। अत्रापि भावप्रत्ययः अस्ति। तर्हि अत्र त्वप्रत्ययार्थः कः इति प्रश्नः। चेत् दण्डः अस्यास्ति इति दण्डी। दण्डी इत्यत्र संयोगादिः नाम दण्डः अस्य अस्ति इति संयोगः खलु। संयोगादिः केन भासते? संसर्गमर्यादया भासते। अतः तत्र प्रत्यये शक्तिः न कल्पनीया इति ते वदन्ति। किन्तु प्रकृतेः दण्डे आश्रये च इन्यादेः प्रत्ययस्य शक्तिः। दण्डः अस्यास्ति इति दण्डी अत इनि ठनौ। कः किं सूत्रम्? अत इनि ठनौ। दण्डः अस्यास्ति इति दण्डी, घटः अस्यास्ति इति घटी। एवमेव दण्डः अस्यास्ति इति दण्डः। अर्ष आद्यजन्तः इति वदन्ति।
एवं घटः अस्यास्ति इति घटः, पटः अस्यास्ति इति पटः। अत्र इनि प्रत्ययः। इतः आरभ्य मीमांसकमतं खलु एतावत्पर्यन्तं सुगमः मार्गः, हैवे। इतः परं यदस्ति क्रॉस रोड सम्यक् न भवति। मीमांसकानां मतं कश्चन क्लेशकरः स्वीकारे। अतः दण्डी इत्यत्र दण्डः अस्य अस्ति, तत्र संयोगः अस्ति खलु। संयोगः कथं भवति? संसर्गमर्यादया संयोगः तत्र भासते। दण्डः अस्यास्ति दण्डी इत्यत्र। अतः तत्र शक्तिः कुत्र कल्पनीया इति चेत् दण्डः प्रकृतिः खलु, प्रकृते दण्डे आश्रयः दण्डः अस्यास्ति दण्डी खलु। कः प्रत्ययः? इनि प्रत्ययः। इन्यादेः नाम इनि प्रत्ययः भवति इति कृत्वा इनि प्रत्यये शक्तिः कल्पनीयः। एवञ्च दण्डी इत्यत्र प्रकृतिजन्यबोधे दण्डादेः प्रकृतिः नाम दण्डशब्दः। प्रकृतिजन्यबोधे दण्डादेः प्रकारतया प्रतीयमानत्वात् तदुत्तरभावप्रत्ययस्य नाम दण्डित्वम् इति भावप्रत्ययस्य कः अर्थः वक्तव्यः अस्माकं मते? सम्बन्धः। परन्तु मीमांसकानां मते दण्डादिरेव अर्थः। मीमांसकानां मते सम्बन्धः नास्ति, दण्डादिरेव अर्थः न सम्बन्धः इति मीमांसकः इति एकः पूर्वपक्षः। नाम किमर्थम् अयम् आगतः इत्युक्ते एतावत्पर्यन्तं कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन इत्युक्तं खलु। दण्डी इत्यत्रापि दण्डः अस्यास्ति दण्डी, तस्मात् भावप्रत्यये दण्डित्वम्। यदा पाचकत्वं सम्बन्धः, ऐन्द्रियत्वं सम्बन्धः, राजपुरुषत्वं सम्बन्धः। अत्रापि दण्डः दण्डी इति तद्धितः अस्ति, तस्मात् भावप्रत्ययः कृतः। तर्हि सम्बन्धः एव भानं भवति खलु भावप्रत्ययेन इत्युक्ते ते तथा नाङ्गीकुर्वन्ति। यत्र पश्यन्तु, दण्डी इत्यादौ प्रकृत्यर्थविशिष्टद्रव्यमात्रवाचकता तद्धितस्येति वदन्तं मीमांसकं मन्यम् आह। मीमांसकं मन्यं नाम आत्मानं मीमांसकं मन्ते। अहं एतादृशः अस्मि, मादृशः भवति। एवम् आत्ममाने कश्च अस्ति खलु मीमांसकम् आत्मानम्। अतः दण्डी इत्यादौ प्रकृत्यर्थविशिष्टद्रव्यमात्रवाचकता तद्धितस्य इति मीमांसकं मन्यं प्रत्याह। अर्धजरतीयं स्यात् दर्शनान्तरगामिनां सिद्धान्ते तु स्थितं पक्षद्वयं त्वादिषु तच्छृणु। अत्र अर्धजरतीयं स्यात् दर्शनान्तरगामिनां सिद्धान्ते तु स्थितं पक्षद्वयं त्वादिषु तच्छृणु। अर्धजरतीयम् इत्यस्ति, अर्थं जरत्याः, अर्धजरति। इदानीं वयं पश्यामश्चेत् चलनचित्रेषु हीरोइन् भवति खलु, मेकअप् विना द्रष्टुं शक्यते वा? मेकअप् विना बहिः आगच्छति चेत् द्रष्टुं शक्यते वा? नाम एषा सा एत्येव वक्तुं न शक्यते। कुतः? युवती न भवति, वार्धके भवति, एवं न वा? नाम सिनेमा मध्ये युवतीरूपेण दर्शनं भवति, अत्र बहिः पश्यामश्चेत् वृद्धा। नाम पश्यन्, एकत्र एकविधं रूपम्, अपरत्र अन्यविधं रूपम्। एवम् इदम् अर्थजरतीयमेव खलु। एकस्मिन् अंशे एकविधं वा, अपरस्मिन् अंशे अपरविधं वा। एवमस्ति। कुक्कुटः अस्ति, कुक्कुटः एकः भागः प्रसवार्थम्, एकः भागः भोजनार्थम्। कर्तुं शक्यते वा? अर्धजरती भवति खलु। यथा अत्र एषा वर्तते, दर्शनेन अयो अस्याः वयः 10 भवति वा, 15 भवति वा, 16 भवति वा इति भाति चित्रे। बहिः पश्यामश्चेत् अयो एषा 55 भवति। एकत्र एकविधम्, अपरत्र अपरविधम्।
तद् अर्थजरतीयम् इति वदन्ति एवं न वा तद् अर्थः इतोपि भिन्नभिन्नः लिखिताः परन्तु अत्र इदमलम् अत्र अर्थजरतीयं स्यात् दर्शनान्तरगामिनाम् अन्यद्दर्शनं दर्शनान्तरं मीमांसकानां सिद्धान्ते तु स्थितं पक्षद्वयं किं तत् त्वादिषु पक्षद्वयमस्ति तत् किं तत् शृणु अत्र अर्थजरतीयं स्यात् अत्र नाम प्रकृते त्वतलादिभावप्रत्ययविषये अर्थजरतीयं स्यात् कथम् अर्थजरतीयं नाम दोषः जरत्याः अर्थम् अर्थजरति जरत्याः अर्थम् अर्थजरति भवति नाम द्वयोः दामोदरत्वं दण्डित्वम् इत्यस्ति दामोदरदण्डिशब्दयोः सम्बन्धवाचकत्वम् अस्ति उभयत्रापि तुल्यमेव दामोदरत्वं दण्डित्वम् इत्यत्रापि शब्दद्वयेपि सम्बन्धवाचकत्वं समानमस्ति तुल्यत्वेपि तदुत्तरभावप्रत्ययेन एकत्र दामोदरत्वमित्यत्र जातेः अभिधानं कुतः दामोदरत्वं कुत्र आयाति रूढिशब्दे आगच्छति दामोदरत्वं कृष्णसर्पत्वम् इत्यत्र आगच्छति खलु दामोदरत्वं जातिः कृष्णसर्पत्वं जातिः रूढिशब्दाः इति कृत्वा अत्र इदं दामोदरदण्डिशब्दयोः सम्बन्धवाचकत्वं तुल्यमस्ति परन्तु दामोदरशब्दात् त्वप्रत्ययः अस्ति दण्डिशब्दादपि त्वप्रत्ययः अस्ति दामोदरत्वं दण्डित्वं तदुत्तरभावप्रत्ययेन नाम दामोदरशब्दात् भावप्रत्यये दण्डिशब्दात् भावप्रत्यये दामोदरत्वं दण्डित्वम् उभयत्रापि त्वप्रत्ययः अस्ति चेत् कः अर्थः भवति दामोदरत्वम् इत्यत्र सम्बन्धः नास्ति कः जातिः जातेः अभिधानम् अर्थात् सम्बन्धस्य अभिधानं नास्ति कृत्तद्धितसमासेभ्यः एव खलु सम्बन्धः भवति भावप्रत्ययेन रूढि अयं दामोदरत्वम् इति शब्दः यः दामोदरशब्दः अस्ति रूढिशब्दः ततः परः यः भावार्थकप्रत्ययः तत्र सम्बन्धः न भवति किन्तु जातिरेव दामोदरत्वम् इत्यत्र जातेः अभिधानम् अर्थात् सम्बन्धस्य अभिधानं नास्ति एवं दण्डित्वम् इत्यत्र तु सम्बन्धाभिधानमिति स्वीकरणम् अयुक्तम् एकत्र एकविधम् अपरत्र अपरविधम् एकस्मिन्नेव तत्र युवती अत्र जरा कथम् एकस्मिन्नेव कर्तुम् अर्थजरतीयं भवति खलु अर्थजरतीयं नाम दोषः जरत्याः अर्थम् अर्थजरति द्वयोः नाम दामोदरदण्डिशब्दयोः सम्बन्धवाचकत्वस्य तुल्यत्वेपि तदुत्तरभावप्रत्ययेन एकत्र दामोदरत्वम् इत्यत्र जातेः अभिधानं कुतः रूढिशब्दः अस्ति इति कृत्वा अर्थात् सम्बन्धस्य अभिधानं नास्ति एवं दण्डित्वम् इत्यत्र तु सम्बन्ध अभिधानमिति स्वीकरणम् अयुक्तम् इदं दामोदरदण्डिशब्दयोः सम्बन्धवाचकत्वं तुल्यम् परन्तु दामोदरत्वम् इत्यत्र विद्यमानः यः भावप्रत्ययः सः किं वदति सम्बन्धं न वदति परन्तु दण्डित्वम् इत्यत्र विद्यमानः यः इत्यत्र विद्यमानः शब्दः सम्बन्ध अभिधानम् इदं वैषम्यं खलु अतः स्वीकरणम् अयुक्तम् तथा च सम्बन्ध अभिधानं न स्यात् किन्तु दण्डादेरेव अभिधानं स्यात् इति दोषः इति मीमांसकमते दण्डीत्यादौ प्रकृत्यर्थविशिष्टद्रव्यमात्रवाचकता तद्धितस्येति वदन्तं मीमांसकं मन्यम् आह अत्र अर्थजरतीयं स्यात् दर्शनान्तरगामिनां सिद्धान्ते तु स्थितं पक्षद्वयं तत्त्वादिषु तच्छृणु अत्र नाम भावप्रत्यय विषये तथा हि दामोदरत्वं घटत्वम् इत्यादौ भावप्रत्ययस्य सम्बन्ध अनभिधायकत्वेन मीमांसक नाम दामोदरत्वं घटत्वं नाम जातिशब्द रूढिशब्दाः खलु तत्र सम्बन्धबोधकत्वं नास्ति मीमांसकानां दण्डित्वमित्यादिष्वपि तदभिधानं न स्यात् कुतः प्रकृतिजन्यबोधे प्रकारः प्रकृत्यर्थसमवेतो हि
तदुत्तरभावप्रत्ययेन अभिधीयते। भावः नाम प्रकृतिजन्यबोधे प्रकारीभूतः भावः। अन्यथा घटत्वमित्यादौ द्रव्यत्वादेः दण्डित्वमित्यादौ दण्डादेश्च तदुत्तरभावप्रत्ययवाच्यता पत्तेः। एतावत्पर्यन्तं मीमांसकानां मतं किञ्चित् निरूपितं। दण्डी इत्यत्र कथं भवति इति। नहीं है और दूसरा है हाँ अस्तु। एतावत्पर्यन्तं किं जातं? सारः कः? तत्र व्याख्याने किं लिखितमिति किञ्चित् वदामि, पश्यन्तु। भावप्रत्ययार्थमिति। भावप्रत्ययः नाम कः? त्वादिभावप्रत्ययार्थमित्यर्थः। त्वादि नाम त्वा त्वल् खलु प्रत्ययार्थं। तेन अत्र घयादिप्रत्ययार्थनिरूपणेऽपि नक्षतिः। मूले टीकायां हरिणा कृतम् इत्युपादानस्य प्रयोजनमाह कृत्तद्धितेति। वार्तिकरूपं वचनम् इति मीमांसकाः स्वीकुर्वन्ति। तेषां भ्रमम् अपाकुर्वन् आह। हरिणा श्लोकरूपं भाष्यव्याख्यानं कृतं। प्रकृतवचनं न श्लोकरूपमिति तेषां भ्रमबीजं स्यात्। हरिणा किं कृतं? श्लोकरूपं भाष्यव्याख्यानं कृतं। श्लोकरूपं भाष्यव्याख्यानं कृतं। प्रकृतवचनं न श्लोकरूपं किन्तु वार्तिकरूपम् इति तेषां भ्रमः। श्लोकरूपस्यैव व्याख्यानं कृतं हरिणा। मीमांसकाः किं वदन्ति? इदं न श्लोकरूपं वार्तिकवचनम् इति। भर्तृहरिणा स्वकृतवाक्यपदीयस्य स्वेनेव काचित् व्याख्या निरमायि। तत्रत्यम् इदं वचनं नाम किं वचनं? कृत्तद्धित समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन अन्यत्र रूढ्य अव्यभिचरित सम्बन्धेभ्यः इति वचनं तत्रत्यमेव वचनम् इति वैयाकरणानाम् आशयः भवति। ननु त्वतलोः इति विशिष्य उपादानेन घयादीनाम् अर्थान्तरकत्वशङ्का स्यात्। नाम अत्र भावप्रत्ययेपि श्यय्यु इत्यादि प्रत्ययाः विहिताः खलु। त्वतलोः त्वप्रत्ययः त्वल्प्रत्यये एव अत्र निर्दिष्टो इति कृत्वा इतरेषां ग्रहणं न भवेत् इति चेत् किमुक्तं? भावप्रत्ययमात्र उपलक्षणम्। उपलक्षणं नाम वक्तव्यस्य एकदेशकथनम् इति कृत्वा इतरेषामपि अत्र ग्रहणं भवति। अतएव कृत्तद्धितसमासेभ्यः इति हरिवचने भावप्रत्ययेनेति सामान्येन उपादानं संगच्छते। ननु तस्य भावः इति सूत्रे भावपदग्रहणात् त्वतलादीनां भावार्थकत्वमेव स्यात् न तु सम्बन्धार्थकत्वम्। अतः हरिग्रन्थाशयं विवृणोति अयमर्थः इति उक्तं। कुत्र? समासशक्तिनिर्णये तथा च सम्बन्धविशिष्टे शक्तिस्वीकारे च प्रकृतिजन्यबोधे प्रकारतया भासमानः धर्मः भावः। तस्य भावस्त्वतलो। तत्र भावो नाम कः? प्रकृतिजन्यबोधे भासमानः धर्मः। प्रकृतिजन्यबोधे प्रकारतया भासमानः धर्मः। इदमपि न विस्मर्तव्यं। प्रकृतिजन्यबोधे प्रकारतया भासमानः धर्मः भावः। तस्य भावस्त्वतलो सूत्रे भावपदार्थः। स एव भावपदार्थः नाम स एव भावप्रत्ययार्थः। भावप्रत्ययः कः? त्वा। प्रकृतिजन्यबोधे प्रकारतया भासमानः धर्मः भावः। स एव प्रत्ययार्थः त्वप्रत्ययार्थः भवति। प्रकृतिजन्यबोधे प्रकारतया भासमानः धर्मः भावः भवति। स एव त्वाद्यर्थः भवति। समासादो सम्बन्धविशिष्टे
शक्तिस्वीकारात् संबंधस्य प्रकृतिजन्यबोधे प्रकारत्वात् संबंधमेव भावप्रत्ययः बोधयति। एवं हरिग्रन्थाशयं प्रदर्श्य मतभेदनिबन्धनम् इति मूलमपि अवतारयति। उक्तेषु पक्षेषु भेदः संसर्गः उभयं वेति वाच्यव्यवस्थितेरिति कारिकाभागेन उक्तेषु त्रिषु पक्षेषु भेदः समासार्थः संसर्गः एवं भेदसंसर्गौ इति पक्षत्रये भेदपक्षे इदं न सम्भवति इति कृत्वा तन्मतेन आह। भेदः समासार्थः इति पक्षे सम्बन्धस्य समासादिजन्यबोधे प्रकारतया अभानात् तदुत्तरभावप्रत्ययस्य सम्बन्धबोधकत्वं न सम्भवति। ननु एतदंशे मतभेदाभावात् इदम् अयुक्तमित्यतः पक्षद्वयेन तथा च भेदपक्षे एव त्वाद्यर्थः इतरपक्षद्वये सम्बन्धस्त्वाद्यर्थ इति भावः। एतावत्पर्यन्तम् एकः कः पठति आरम्भादारभ्य एतावत्पर्यन्तम् एकः भवतामिच्छा लाटरी भावप्रत्ययार्थमाह इत्यारभ्य प्रथमकारिकान्तिमपर्यन्तं नाम सत्सत्तसम्बन्धः पर्यन्तम् शनैः शनैः अर्थं बुद्ध्वा एक एव अन्ये मास्तु। भावप्रत्ययविषये वदति भावप्रत्ययः कः इति चेत् कृत्तसमासेभ्यः भावप्रत्ययेन सम्बन्धः कृत्तसमासेभ्यः समासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन मूलं मूलम् भावप्रत्ययार्थम् आह कृत्तद्धितसमासेभ्यो मतभेदनिबन्धनं त्वतलोरर्थकथनं टीकायां हरिणा कृतम्। कृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन अन्यत्र रूढ्यभिन्नरूप अव्यभिचरितसम्बन्धेभ्यः इति वार्तिकवचनम् इति मीमांसकादीनां भ्रमम् अपाकुर्वन् आह टीकायाम् इति। भर्तृहरिणा महाभाष्य टीकायाम् इत्यर्थः। त्वतलोः इति भावप्रत्ययमात्रोपलक्षणम्। अयम् अर्थः समासादौ शक्तिः कल्प्यमाना राजादिसम्बन्धविशिष्टे कल्प्यते इत्युक्तम्। तथा च तदुत्तरभावप्रत्ययः सम्बन्धं वदति इत्यर्थः। एतत् अपि भेदः संसर्गः उभयं वा इत्युक्तेषु पक्षेषु भेदपक्षे न सम्भवति इत्यतः आह मतभेद इति पक्षभेदेन इत्यर्थः। एवञ्च राजपुरुषत्वम् औपगवत्वम् पक्तृत्वम् इत्यादौ स्वस्वामिभावसम्बन्धः अपत्यापत्यवत् सम्बन्धः क्रियाकारकभावसम्बन्धः इति अन्वयबोधः। औपगवादौ अव्यभिचरितसम्बन्धे तु अर्थान्तरवृत्तिः तद्धितः उदाहर्यः। दामोदरत्वं कृष्णसर्पत्वम् इत्यादौ जातिविशेषबोधात् आह अन्यत्र इति। रूढेः अभिन्नरूपात् अव्यभिचरितसम्बन्धेभ्यः च अन्यत्र इत्यर्थः। रूढि उक्ता। द्वितीयं यथा शुक्लत्वम् अत्र तदस्यास्त्यस्मिन्निति मतु इति मतुपः गुणवचनेभ्यो मतुपो लुगिष्टः इति लुप्तत्वात् तद्धितान्तत्वेपि घटः शुक्लः इति अभेदप्रत्ययात् गुणस्यैव प्रकारत्वेन भानं जायते। तृतीयं सतोभावः सत्ता इति। अत्र जातौ एव प्रत्ययः इति दिक्। अत्र न्यायद्वयम् आगतम्। अव्यभिचरितसम्बन्धेभ्यः इत्यत्र जन्यजनकभावसम्बन्धः कदापि न व्यभिचरति। कः न्यायः उक्तः? सम्भवव्यभिचाराभ्यां स्यात् विशेषणमर्थवत्। तदपि अवश्यं स्मर्तव्यम्। एवम् उपलक्षणं नाम वक्तव्यस्य एकदेशकथनम्। एवम् एतावत्पर्यन्तम् अत्र यः मुख्यः अंशः अतः जातः। एवम् मध्याह्ने किं कुर्मः?
समस्तस्यापि एकं फैनल् रूपेण किञ्चित् विचारयामः। तत्र मम सविधे एकं पुस्तकमस्ति, तत्र सरलार्थः लिखितः। इदानीं त्वाप्रत्ययः अस्ति, त्वाप्रत्ययार्थः कः? ह्यः चिन्तितं सामानाधिकरण्यं, पूर्वकालिकत्वम्, उत्तरकालिकत्वं, संसर्गः, व्याप्यत्वं, मुखं व्यादाय स्वप्रति अहिततिष्ठति इत्यादि स्थलेषु। एवम् अभेदकत्वसङ्ख्यानिर्णये कति पक्षाः, संख्याविवक्षानिर्णये कथं तत्र उद्देशगतम् एकत्वं विवक्षणीयं वा न वा, विधेयगतम् एकत्वं विवक्षणीयं वा न वा, यत्र एते केचन पक्षाः निरूपिताः, तान् एकवारं क्रोडीकुर्मः। एतावत्पर्यन्तं किमपि अवगतं वा? यत् पठितं वा, पठितेषु प्रकरणेषु किमपि किञ्चिदपि ज्ञातं वा? तत्र शिरःकम्पने ये क्रियते चेत् उभयं भवति, उभयमित्याह। उभयम् अर्थं वा अनर्थं वा ज्ञायते। अत्र सन्देहः अस्ति वा कोऽपि? अत्र प्रश्नः अस्ति चेत् पृच्छन्तु। पाचकः इत्यतः भावप्रत्ययः। पाचकः इत्यस्य पक्तृत्वं, पाचकत्वं, पक्ता, पाचकत्वम् इति भवति वा? पाचकत्वं नाम पाचकत्वं यथा उपगवत्वं, राजपुरुषत्वं, यथा पाचकः पाचकत्वं। पाचकः कृदन्तः, तस्मात् तत्प्रत्यये पाचकत्वम्। पक्ता कृदन्तः खलु, पक्तृशब्दात् नुय् तृचौ, तृच् प्रत्यये पक्ता, पाचकत्वं, कर्तृत्वं, भोक्तृत्वं, भोक्ता, सर्वे तृतीयशब्दाः। भोक्तृत्वं, गन्ता, तृच् प्रति गन्तृत्वं, द्रष्टा, द्रष्टृत्वं। सर्वत्र नाम रूढिशब्दान्, रूढि अभिन्न रूपशब्दान्, अव्यभिचरितशब्दान् सर्वत्र वर्जयित्वा सर्वत्र सम्बन्धमेव अभिददात अयं भावप्रत्ययः। तद्धितान्तस्य उदाहरणम् औपगवत्वमिति वक्तुं न शक्यते। न शक्यते। कुतः, कथं, कुतः, केन विरोधः? जनजनकभावः कदापि व्यभिचरितः न भवति। कदापि न व्यभिचरते। अतः अन्यार्थकतद्धितस्य उदाहरणं दातव्यम्। ऐन्द्री, आक्षिकः, कोऽपि तद्धितः नाम अपत्यार्थभिन्नः, अपत्यार्थकभिन्नः प्रत्ययः। अपत्यार्थे चेत् सर्वदा जन्यजनकभावसम्बन्धः कदापि, अतः तद्भिन्नार्थे एव तथैव लिखितम्। औपगवादो अव्यभिचरितसम्बन्धे तु अर्थान्तरवृत्तिः तद्धितः, अन्यः अर्थः अर्थान्तरः। अन्यस्मिन् नाम अपत्यभिन्ने अर्थे विद्यमानः प्रत्ययः उदाहर्तव्यः। ततम् वचनं किमस्ति भोः? एतद् वचनं किमस्ति? सम्पूर्णं वचनं किमस्ति? भावप्रत्ययेन भिन्नरूपाभ्यभिचरितसम्बन्धेभ्यः इति।
वृत्तद्धितसमासेभ्यः सम्बन्धाभिधानं भावप्रत्ययेन अन्यत्र रूढ्यभिन्न अव्यभिचरितसम्बन्धेभ्यः। नाम रूढिशब्दान् अभिन्न रूपशब्दान् व्यभिचरितशब्दान् वर्जयित्वा नाम त्रिषु स्थलेषु अत्र यः भावप्रत्ययः भवति सः भावप्रत्ययः सम्बन्धं न बोधयति, जातिमेव बोधयति। वृत्तद्धित सर्वत्र जातिः इति न, नाम तेषां मतभेदः। दण्डित्वम् इत्यादि स्थलेषु उक्तं खलु, अतः सम्बन्धार्थं नाङ्गीकुर्वन्ति। तत्तु अर्थजरतीयः, एकत्र एकस्मिन् अंशे सम्बन्धाभिधानम् अपरस्मिन् अंशे सम्बन्धाभिधानं न इति कथनम् अयुक्तं भवति। का पंक्तिः महाभाष्य टीकायां उक्तं खलु, हरिणा श्लोकरूपं व्याख्यानं कृतमिति। परन्तु महाभाष्ये वा कुत्रापि आनुपूर्वीरूपेण न उपलभ्यते। एवं क्रियाविशेषणानां कर्मत्वं क्लीबता च इति वचनमेकमस्ति। क्रियाविशेषणानां स्तोकं पचति, स्तोकं मृदु पचति। स्तोकं नाम किञ्चित्, नाम यदा शोभनं पचति, शोभनं पाचकः शोभनं पचति, योग्यं यथा स्यात् तथा। स्तोकं पचति इत्युक्ते नाम तण्डुल तत्र भवति खलु, जले स्थापयामः। पूर्वकाले कुक्कर् रैस् कुक्कर् नासीत् खलु, तदा ते मृदुत्वम् आगतं वा न वा इति एकं पश्यन्ति वा सर्वं पश्यन्ति वा? तद् स्थालीपुलाकन्यायः। स्थालीपुलाकन्यायः नाम सर्वस्यापि तण्डुलस्य स्पर्शनं न कर्तव्यम्। एकत्र मृदुत्वं चेत् अन्यत्र सर्वत्रापि मृदुत्वम् आयाति। अतः स्थालीपुलाकन्यायः नाम तदेव स्थालीपुलाकन्यायः। एकम् अलम् मृदुत्वम् आगतं वा न वा। स्तोकं पचति इत्युक्ते किञ्चित् मृदुत्वम् आगतम्। एवं मृदु पचति, स्तोकं पचति मृदु पचति इत्यत्र द्वितीया सम्पादनार्थं तद्वचनं तदपि वचनरूपेण आगतं। क्रियाविशेषणानां कर्मत्वं क्लीबता च इत्यपि आनुपूर्वीरूपेण कुत्रापि न लभ्यते। कर्तुरीप्सितं कर्म, सामान्येन नपुंसकम् इत्यादि सूत्रसिद्धार्थ अनुवाद एव। एवं यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।